श्रीगन्धं कृष्णं वन्दे जगद्गुरु गोपिकानां कुञ्जवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरु श्रीवत्साङ्गं महोरस्वं वनमालाविराजितं शङ्खचक्रधरं जगद्गुरुं कुटिलालसंयुक्तं भोजनकारणं गणककुण्डलधरदेवं कृष्णं वन्दे जगद्गुरुं उत्पल्लवद्भद्राशं नीलश्रीमोदसन्निभं श्रीगन्धं कृष्णं वन्दे जगद्गुरु गोपिकानां विराजितं शङ्खचक्रधरदेवं कृष्णं वन्दे जगद्गुरुं गोविन्दा शिरोरत्नं कृष्णं वन्दे जगद्गुरुं रुक्मिणीकेन संयुक्तं वेदाम्बरशोभितं जगद्गुरुं श्रीवत्साङ्गं महोरस्वं वनमालाविराजितं शङ्खचक्रधरदेवं कृष्णं वन्दे जगद्गुरुं वसुदेवोकमन्ता गोविन्दा गोविन्दा అందరికీ శ్రేయస్సు ఈ పిరమిడ్ ధ్యానం ఇదే సత్యమంటూ ఇదే వేదమంటూ చూపిస్తుందండి మన పిరమిడ్ ధ్యానం తల్లి గోదావరి సాగిపోతున్నది ధ్యాన సాగరమున సాగిపోతున్నది దేశాలకు సాగిపోతున్నది ఈ ప్రపంచమంతా నిండి